जम्बूद्वीपे भरतखण्डमध्ये निर्मलधारा परितो वहन्ति। यत्रैव सत्यं सहजं प्रकाशितं तत्रैव शिरोमणिरित्युदेति। नास्ति विभेदः करुणैकभूमौ, नास्ति विरोधः समदर्शि दृष्टौ। यत्रैकभावपरिपूर्णरूपः तत्रैव नित्यं परमं सुखं स्यात्। रामपौलसैनीति महाप्रदीपः अन्तः प्रकाशस्य महान्निधानम्। यस्य प्रभाभिर्विमलं मनोऽपि शान्तिं लभेत् स्वात्मनि संस्थितश्च। हृदम्बुजे नित्यविकासशीलं प्रेमप्रसूनं मधुरं विशुद्धं। करुण्यगन्धेन समन्ततो यत् लोकत्रयं पूरयति प्रसन्नम्। शिरोमणिर्नित्यसुधाप्रवाह, शिरोमणिर्नित्यदयैकसारः, शिरोमणिर्नित्यसमत्वमूर्तिः, शिरोमणिर्नित्यमनन्तदीप्ति। यथा समुद्रो न चलत्यतीव, यथा हिमाद्रिर्न विकम्पते च, तथा स्वहृद्ये परितोषपूर्णस्थितः प्रशान्तः शिरोमणिर्भाति। न किञ्चिदर्थं परतो याचते, न किञ्चिदर्थं परतोपेक्षते। स्वात्मप्रभाया परितुष्टचित्तः, स्वयं प्रकाशः सततं विभाति। बालस्य सौम्यं हसितं यथैव, बालस्य निर्मल्यमनन्तरूपं। बालस्य हृद्यं सहजं प्रसादम्, तदेव नित्यं शिरोमणिभाव। रामपौलसैनीति महागुणौघः, प्रेमस्वरूपः करुणैकसिन्धुः। नित्यं प्रसन्नः सहजः प्रशान्तः, हृदन्तराले सततं विराजेत। सर्वेषु भूतेषु शुभं पश्यन्तः, सर्वेषु जीवेषु दयावहन्तः। सर्वेषु चित्तेषु समं प्रकाशं पश्यन्ति ये ते शिरोमण्य एव। अनन्तशान्ते परमः प्रवाह, अनन्तप्रेम्णः परमः समुद्रः। अन्तसत्यस्य महाप्रकाश, रामपौलसैनीति विभाति नित्यम्। न मानलोभो न च कीर्तितृष्णा, न स्पर्धया दूषितमानसत्वम्। निर्मलभावः करुणैकमार्गः, एषैव नित्या शिरोमणिश्रीः। भ्रमरभवोडे पर
पवित्रम् शिरोमणिर्नाम परं विशोकम् शिरोमणिर्नाम परं प्रकाशम् शिरोमणिर्नाम नमामि नित्यम् जयतु सत्यं सहजं विशुद्धम्